अथ श्रीषोडशी अष्टोत्तरशतनामस्तोत्रम्। भृगुरुवाच। चतुर्वक्त्रजगन्नाथ स्तोत्रं वद मयि प्रभो, यस्यानुष्ठानमात्रेण नरो भक्तिमवाप्नुयात्। ब्रह्मोवाच। सहस्रनाम्नाम् आकृष्य नाम्नाम् अष्टोत्तरं शतं, गुह्याद्गुह्यतरं गुह्यं सुन्दर्याः परिकीर्तितम्। अस्य श्रीषोडश्यष्टोत्तरशतनामस्तोत्रस्य शम्भुर्ऋषिः, अनुष्टुप्छन्दः, श्रीषोडशी देवता, धर्मार्थकाममोक्षसिद्ध्यर्थे जपे विनियोगः। त्रिपुरा षोडशी माता त्र्यक्षरा त्रितयात्रयी, सुन्दरी सुमुखी सेव्या सामवेदपरायणा। शारदा शब्दनिलया सागरा सरिदम्बरा, शुद्धा शुद्धतनुः साध्वी शिवध्यानपरायणा। स्वामिनी शम्भुवनिता शाम्भवी च सरस्वती, समुद्रमथिनी शीघ्रगामिनी शीघ्रसिद्धिदा। साधुसेव्या साधुगम्या साधुसन्तुष्टमानसा, खट्वाङ्गधारिणी खर्वा खड्गकर्फरधारिणी। षड्वर्गभावरहिता षड्वर्गपरिचारिका, षड्वर्गा च षडङ्गा च षोडा षोडशवार्षिकी। क्रतुरूपा क्रतुमती ऋभुक्ष क्रतुमण्डिता, कवर्गादीपवर्गान्ता अन्तस्थानन्तरूपिणी। अकाराकाररहिता कालमृत्युजरापहा, तन्वी तत्त्वेश्वरी तारा त्रिवर्षा ज्ञानरूपिणी। काली कराळी कामेशी छाया संज्ञाप्यरुन्धती, निर्विकल्पा महावेगा महोत्साहा महोदरी। मेघा बलाका विमला विमलज्ञानदायिनी, गौरी वसुन्धरा गोप्त्री गवां पतिनिषेविता। भगाङ्गा भगरूपा च भक्तिभावपरायणा, छिन्नमस्ता महाधूमा तथा धूम्रविभूषणा। धर्मकर्मादिरहिता धर्मकर्मपरायणा, सीता मातङ्गिनी मेघा मधुदैत्यविनाशिनी। भैरवी भुवना माता भयदा भवसुन्दरी, भावुका बगलाकृत्या बाला त्रिपुरसुन्दरी। रोहिणी रेवती रम्या रम्भा रावणवन्दिता, शतयज्ञमयी सत्त्वा शतऋतुवरप्रदा। शतचन्द्रानना देवी सहस्रादित्यसन्निभा, सोमसूर्याग्निनयना व्याघ्रचर्माम्बरावृता। अर्धेन्दुधारिणी मत्ता मदिरा मदिरेक्षणा, इति ते कथितं गोप्यं नाम्नाम् अष्टोत्तरं शतम्। सुन्दर्याः सर्वदं सेव्यं महापातकनाशनं, गोपनीयं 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 कलौ युगे। सहस्रनामपाठस्य फलं यद्वै प्रकीर्तितं, तस्मात् कोटिगुणं पुण्यं स्तवस्यास्य प्रकीर्तिनम्। पठेत् सदा भक्तियुतो नरो यो निशीथकालेऽप्यरुणोदये वा, प्रदोषकाले नवमी दिनेऽथवा, लभेत भोगान् परमाद्भुतान् प्रियान्। इति ब्रह्मयामले पूर्वखण्डे षोडश्यष्टोत्तरशतनामस्तोत्रम्।